अथ पञ्चायुधस्तोत्रम्। ॐ अस्मद्गुरुभ्यो नमः। स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदच्छरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्या शनिबाणवर्षि शार्ङ्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां स्तवं पठेत् योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इदं पठं स्तोत्रमणाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः। सशङ्खचक्रं सगदासि सार्गं पीताम्बरं कौस्तुभवत्सचिह्नं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। ॐ अस्मद्गुरुभ्यो नमः।